अथ पञ्चमोऽध्यायः मनुस्मृतिः। श्रुत्वैतान् ऋषयो धर्मान् स्नातकस्य यथोदितान् इदमूचुर्महात्मानम् अनलप्रभवं भृगुम्। एवं यथोक्तं विप्राणां स्वधर्ममनुतिष्ठताम् कथं मृत्युः प्रभवति वेदशास्त्रविदां प्रभो। सतानुवाच धर्मात्मा महर्षीन्मानवो भृगुः श्रूयतां येन दोषेण मृत्युर्विप्राञ्जिघांसति। अनभ्यासेन वेदानाम् आचारस्य च वर्जनात् आलस्यादन्नदोषाच्च मृत्युर्विप्राञ्जिघांसति। लशुनं गृञ्जनं चैव पलाण्डुं कवकानि च अभक्ष्याणि द्विजातीनाम् अमेध्यप्रभवाणि च। फर्स्ट टू फिफ्थ श्लोक ऑफ फिफ्थ अध्याय मनुस्मृति। लोहितान् वृक्षनिर्यासान् वृश्चन प्रभवांस्तथा शेलुङ्गव्यं च पेयूषं प्रयत्नेन विवर्जयेत्। वृथा कृसरसंयावं पायसापूपमेव च अनुपाकृतमांसानि देवान्नानि हवींषि च। अनिर्दशाया गोः क्षीरम् औष्ट्रमैकशफं तथा आविकं सन्धिनी क्षीरं विवत्सायाश्च गोः पयः। क्षीराणि यान्यभक्षाणि तद्विकाराशने बुधः सप्तरात्रं व्रतं कुर्यात् प्रयत्नेन समाहितः। आरण्यानां च सर्वेषां मृगाणां माहिषं विना स्त्रीक्षीरं चैव वर्ज्यानि सर्वशुक्तानि चैव हि। दधिभक्ष्यं च शुक्तेषु सर्वं च दधिसम्भवम् यानि चैवाभिषूयन्ते पुष्पमूलफलैः शुभैः। सिक्स्थ टू टेन्थ श्लोक ऑफ फिफ्थ अध्याय मनुस्मृति। क्रव्यादान् शकुनान् सर्वान् तथा ग्रामनिवासिनः अनिर्दिष्टान् चैकशफान् टिट्टिभं च विवर्जयेत्। कलविङ्कं प्लवं हंसं चक्राह्वं ग्रामकुक्कुटं सारसं रज्जुवालं च दात्यूहं शुकसारिके। प्रतुदाञ्जालपादांश्च कोयष्टिनखविष्किरान् निमज्जतश्च मत्स्यादान् शौनं वल्लूरमेव च बकं चैव बलाकाञ्च काकोलं खञ्जरीटकम्। मत्स्यादान् विड्वराहांश्च मत्स्यानेव च सर्वशः। यो यस्य मांसमश्नाति स तन्मांसाद उच्यते मत्स्यादः सर्वमांसादः तस्मात् मत्स्यान् विवर्जयेत्। 11th to 15th श्लोक of 5th अध्याय मनुस्मृति। पाठीनरोहितावाद्यौ नियुक्तौ हव्यकव्ययोः
राजीवान् सिंहतुण्डांश्च सशल्कांश्चैव सर्वशः न भक्षयेदेकचरान् अज्ञातांश्च मृगद्विजान् भक्ष्येष्वपि समुद्दिष्टान् सर्वान् पञ्चनखांस्तथा श्वाविधं शल्यकं गोधां खड्गकूर्मशशांस्तथा भक्ष्यान् पञ्चनखेष्वाहुः अनुष्ट्रांश्चैकतोदतः छत्राकं विड्वराहं च लशुनं ग्रामकुक्कुटं पलाण्डुं गृञ्जनं चैव मत्या जग्ध्वापते द्विजः अमत्यैतानि षड्जग्ध्वा कृच्छ्रं सान्तपनं चरेत् यति चान्द्रायणं वापि शेषेषूपवसेदहः 16th to 20th shloka of 5th adhyaya Manusmriti. संवत्सरस्यैकमपि चरेत् कृच्छ्रं द्विजोत्तमः अज्ञातभुक्तशुद्ध्यर्थं ज्ञातस्य तु विशेषतः यज्ञार्थं ब्राह्मणैर्वध्याः प्रशस्ता मृगपक्षिणः भृत्यानां चैव वृत्त्यर्थम् अगस्त्यो ह्याचरत् पुरा बभूवर्हि पुरोडाशा भक्ष्याणां मृगपक्षिणां पुराणेष्वपि यज्ञेषु ब्रह्मक्षत्रसवेषु च यत्किञ्चित् स्नेहसंयुक्तं भक्ष्यं भोज्यमगर्हितं तत्पर्युषितमप्याद्यं हविष्येषं च यद्भवेत् चिरस्थमपि त्वाद्यम् अस्नेहाक्तं द्विजातिभिः यवगोधूमजं सर्वं पयसश्चैव विक्रिया 21st to 25th shloka of 5th adhyaya Manusmriti. एतदुक्तं द्विजातीनां भक्ष्या भक्ष्यमशेषतः मांसस्यातः प्रवक्ष्यामि विधिं भक्षणवर्जने प्रोक्षितं भक्षयेन्मांसं ब्राह्मणानां च काम्यया यथा विधिनियुक्तस्तु प्राणानामेव चात्यये प्राणस्यान्नमिदं सर्वं प्रजापतिरकल्पयत् स्थावरं जङ्गमं चैव सर्वं प्राणस्य भोजनम् चराणामन्नमचरा दंष्ट्रिणामप्यदंष्ट्रिणः अहस्ताश्च सहस्तानां शूराणां चैव भीरवः नात्ता दुष्कृत्यदन्नाद्यान् प्राणिनो हन्यहन्यपि धात्रैव सृष्टा ह्याद्याश्च प्राणिनोत्तार एव च 26th to 30th shloka of 5th adhyaya Manusmriti. यज्ञाय जग्धर्मांसस्य येत्येष दैवो विधिः स्मृतः अतोऽन्यथा प्रवृत्तिस्तु राक्षसो विधिरुच्यते क्रीत्वा स्वयं व्याप्युत्पाद्य परोपकृतमेव वा देवान् पितॄंश्चार्चयित्वा खादन्मांसं न दुष्यति नाद्यादविधिना मांसं विधिज्ञो नापदिद्विजः जग्द्वा ह्यविधिना मांसं
प्रेत्यतैरद्यते वशः न तादृशं भवत्येनो मृगहन्तुर्धनार्थिनः यादृशं भवति प्रेत्य वृथा मांसानि खादतः नियुक्तस्तु यथा न्यायं यो मांसं नात्ति मानवः स प्रेत्य पशुतां याति संभवानेकविंशतिम् 31st to 35th श्लोक of 5th अध्याय मनुस्मृति असंस्कृतान् पशून् मन्त्रैः नाद्याद्विप्रः कदाचन मन्त्रैस्तु संस्कृतानद्यात् शाश्वतं विधिमास्थितः कुर्याद्धृतपशुं सङ्गे कुर्यात्पिष्टपशुं तथा नत्वेव तु वृथा हन्तुं पशुमिच्छेत् कदाचन यावन्ति पशुरोमाणि तावत् कृत्वोऽहमारणं वृथा पशुघ्नः प्राप्नोति प्रेत्यजन्मनि जन्मनि यज्ञार्थं पशवः सृष्टाः स्वयमेव स्वयंभुवा यज्ञस्य भूत्यै सर्वस्य तस्माद्यज्ञे वधो वधः ओषध्यः पशवो वृक्षाः तिर्यञ्चः पक्षिणस्तथा यज्ञार्थं निधनं प्राप्ताः प्राप्नुवन्त्युत्सृतीः पुनः 36 to 40th श्लोक of 5th अध्याय मनुस्मृति मधुपर्के च यज्ञे च पितृदैवतकर्मणि अत्रैव पशवो हिंस्या नान्यत्रेत्यब्रवीन्मनुः येष्वर्थेषु पशून् हिंसन् वेद तत्त्वार्थविद्विजः आत्मानं च पशुं चैव गमयत्युत्तमां गतिम् गृहे गुरावरण्ये वा निवसन्नात्मवान् द्विजः नावेदविहितां हिंसाम् आपद्यपि समाचरेत् यावेदविहिता हिंसा नियतास्मिंश्चराचरे अहिंसामेव तां विद्यात् वेदाद्धर्मो हि निर्बभौ यो हिंसकानि भूतानि हिनस्त्यात्मसुखेच्छया स जीवंश्च मृतश्चैव न क्वचित् सुखमेधते 41st to 45th श्लोक of 5th अध्याय मनुस्मृति यो बन्धनवधः क्लेशान् प्राणिनान्न चिकीर्षति स सर्वस्य हितप्रेप्सुः सुखमत्यन्तमश्नुते यद्ध्यायति यत्कुरुते धृतिं बध्नाति यत्र च तदवाप्नोत्ययत्नेन यो हिनस्ति न किञ्चन नाकृत्वा प्राणिनां हिंसां मांसमुत्पद्यते क्वचित् न च प्राणिवधः स्वर्ग्यः तस्मान् मांसं विवर्जयेत् समुत्पत्तिं च मांसस्य वधबन्धौ च देहिनां प्रसमीक्ष्य निवर्तेत सर्वमांसस्य भक्षणात् न भक्षयति यो मांसं विधिं हित्वा पिशाचवत् स लोके प्रियतां याति व्याधिभिश्च न पीड्यते
46th to 50th shloka of 5th adhyaya Manusmriti. अनुमन्ता विशसिता निहन्ता क्रय विक्रयी संस्कर्ता चोपहर्ता च खादकश्चेति घातकाः स्वमांसं परमांसेन यो वर्धयितुमिच्छति अनभ्यर्च्य पितॄन् देवान् ततोऽन्यो नास्त्यपुण्यकृत् वर्षे वर्षेष्वमेधेन यो यजेत शतं समाः मांसानि च न खादेद्यः तयोः पुण्यफलं समम् सदा यजति यज्ञेन सदा दानानि यच्छति स तपस्वी सदा विप्रो यश्च मांसं विवर्जयेत् फलमूलाशनैर्मेध्यैः मुन्यन्नानाञ्च भोजनैः न तत्फलमवाप्नोति यन्मांसपरिवर्जनात् मांसभक्षयिता मुत्र यस्य मांसमिहाद्म्यहम् एतन्मांसस्य मांसत्वं प्रवदन्ति मनीषिणः. 51st to 55th shloka of 5th adhyaya Manusmriti. न मांसभक्षणे दोषो न मध्ये न च मैथुने प्रवृत्तिरेषा भूतानां निवृत्तिस्तु महाफला प्रेतशुद्धिं प्रवक्ष्यामि द्रव्यशुद्धिं तथैव च चतुर्णामपि वर्णानां यथावदनुपूर्वशः दन्तजातेऽनुजाते च कृतचूडे च संस्थिते अशुद्धा बान्धवाः सर्वे सूतके च तथोच्यते दशाहंसावमाशौचं सपिण्डेषु विधीयते अर्वाक्सञ्चयनादस्न्यां त्र्यहमेकाहमेव वा सपिण्डता तु पुरुषे सप्तमे विनिवर्तते समानोदकभावस्तु जन्मनाम्नोरवेदने. 56th to 60th shloka of 5th adhyaya Manusmriti. यथेदं शावमाशौचं सपिण्डेषु विधीयते जननेऽप्येवमेव स्यात् निपुणं शुद्धिमिच्छताम् उभयत्र दशाहानि कुलस्यान्नं न भुज्यते दानं प्रतिग्रहो यज्ञः स्वाध्यायश्च निवर्तते सर्वेषां शावमाशौचं मातापित्रोस्तु सूतकं सूतकं मातुरेव स्यात् उपस्पृश्य पिता शुचिः सत्रधर्मप्रवृत्तस्य दानधर्मफलैषिणः त्रेताधर्मापरोधार्थम् अरण्यस्यैतदुच्यते निरस्यतु पुमान् शुक्रम् उपस्पृश्यैव शुध्यति वैजिकादभिसम्बन्धात् अनुरुन्ध्यादघं त्र्यहम् जननेऽप्येवमेव स्यात् मातापित्रोस्तु सूतकं
सूतकं मातुरेव स्यात् उपस्पृश्य पिता शुचिः अह्ना चैकेन रात्र्या च त्रिरात्र्यैरेव च त्रिभिः शवस्पर्शो विशुध्यन्ति त्र्यहादुदकदायिनः गुरोः प्रेतस्य शिष्यस्तु पितृमेधं समाचरन् प्रेतहारैः समं तत्र दशरात्रेण शुध्यते 61st to 65th shloka of 5th adhyaya Manusmriti. रात्रिभिर्मासतुल्याभिः गर्भस्रावे विशुध्यति रजस्युपरते साध्वी स्नानेन स्त्रीरजस्वला नृणामकृतचूडानां विशुद्धिर्नैशिकी स्मृता निवृत्तचूडकानां तु त्रिरात्राच्छुद्धिरिष्यते प्राक्संस्कारप्रमीतानां वर्णानामविशेषतः त्रिरात्रात्तु भवेच्छुद्धिः कन्यास्वह्नो विधीयते अदन्तजन्मनः सद्य आचूडान्नैशिकी स्मृता त्रिरात्रमावृताद्देशात् दशरात्रमतः परम् परपूर्वासु भार्यासु पुत्रेषु प्रकृतेषु च मातामहे त्रिरात्रन्तु एकाहं त्वसपिण्डतः ऊनद्विवार्षिकं प्रेतं निदद्धिर्बान्धवा बहिः अलङ्कृत्य शुचौ भूमौ अस्थिसञ्चयनादृते नास्य कार्योऽग्निसंस्कारो न च कार्योदकक्रिया अरण्ये काष्ठवत् त्यक्त्वा क्षेपेयुस्त्र्यहमेव च नात्रिवर्षस्य कर्तव्या बान्धवैरुदकक्रिया जातदन्तस्य वा कुर्युः नाम्नि वापि कृते सति 66th to 70th shloka of 5th adhyaya Manusmriti. सब्रह्मचारिण्येकाहम् अतीते क्षपणं स्मृतं जन्मन्येकोदकानां तु त्रिरात्राच्छुद्धिरिष्यते स्त्रीणामसंस्कृतानां तु त्र्यहाच्छुद्यन्ति बान्धवाः यथोक्तेनैव कल्पेन शुध्यन्ति तु सनाभयः परपूर्वासु पुत्रेषु सूतके मृतकेषु च मातामहे त्रिरात्रं स्यात् एकाहन्तु सपिण्डने अक्षारलवणान्नास्युः निमज्जेयुश्च ते त्र्यहम् मांसाशनञ्च नाश्नीयुः शयीरंश्च पृथक्क्षितौ सन्निधावेश वैकल्पः शावशौचस्य कीर्तितः असन्निधावयं ज्ञेयो विधिः सम्बन्धि बान्धवैः विगतन्तु विदेशस्थं शृणुयाद्यो ह्यनिर्दशम् यच्छेषं दशरात्रस्य तावदेवाशुचिर्भवेत् मासत्रये त्रिरात्रं स्यात् षण्मासे पक्षिणी तथा अहस्तु नवमादर्वाक् ऊर्ध्वं स्नानेन शुध्यति
71st to 75th shloka of 5th adhyaya Manusmriti. अतिक्रान्ते दशाहे च त्रिरात्रमशुचिर्भवेत् संवत्सरे व्यतीते तु स्पृष्ट्वैवापो विशुध्यति निर्दशं ज्ञातिमरणं श्रुत्वा पुत्रस्य जन्म च स वासा जलमाप्लुत्य शुद्धो भवति मानवः बाले देशान्तरस्थे च पृथक् पिण्डे च संस्थिते स वासा जलमाप्लुत्य सद्य एव विशुध्यति अन्तर्दशाहे स्यातां चेत्पुनर्मरणजन्मनि तावत् स्यादशुचिर्विप्रो यावत् तत्स्यादनिर्दशम् त्रिरात्रमाहुराशौचम् आचार्ये संस्थिते सति तस्य पुत्रे च पत्न्याञ्च दिवारात्रमिति स्थितिः. 76th to 80th shloka of 5th adhyaya Manusmriti. श्रोत्रिये तूपसम्पन्ने त्रिरात्रमशुचिर्भवेत् मातुले पक्षिणीं रात्रिं शिष्यर्त्विग्बान्धवेषु च प्रेते राजनि सज्ज्योतिः यस्य स्याद्विषये स्थितः अश्रोत्रिये त्वः कृत्स्नम् अनूचाने तथा गुरौ शुद्ध्येद्विप्रो दशाहेन द्वादशाहेन भूमिपः वैश्यः पञ्चदशाहेन शूद्रो मासेन शुध्यति क्षत्रविच्छूद्रदायादा स्युश्चेद्विप्रस्य बान्धवाः तेषामशौचं विप्रस्य दशाच्छुद्धिरिष्यते राजन्यवैश्ययोश्चैवं हीनयोनिषु बन्धुषु स्वमेव शौचं कुर्वीत विशुद्ध्यर्थमिति स्थितिः विप्रशुद्धेद्दशाहेन जन्महानौ स्वयोनिषु षड्भिस्त्रिभिरथैकेन क्षत्रविच्छूद्रयोनिषु सर्वे चोत्तमवर्णास्तु शौचं कुर्युरतन्द्रिताः तद्वर्णविधिदृष्टेन स्वन्तु शौचं स्वयोनिषु न वर्धयेदघाहानि प्रत्यूहेन्नाग्निषु क्रियाः न च तत्कर्म कुर्वाणः सनाभ्योऽप्यशुचिर्भवेत् दिवा कीर्तिमुदक्याञ्च पतितं सूतिकां तथा शवं तत्स्पृष्टिनं चैव स्पृष्ट्वा स्नानेन शुध्यति. 81st to 85th shloka of 5th adhyaya Manusmriti. आचम्य प्रयतो नित्यं जपेदशुचिदर्शने सौरान् मन्त्रान् यथोत्साहं पावमानीश्च शक्तितः नारं स्पृष्ट्वा स्थिसस्नेहं स्नात्वा विप्रो विशुध्यति आचम्यैव तु निस्नेहं गामालभ्यार्कमीक्ष्य वा आदिष्टीनोदकं कुर्यात् आव्रतस्य समापनात् समाप्ते तूदकं कृत्वा त्रिरात्रेणैव शुध्यति वृथा संकरजातानां
प्रव्रज्यासु च तिष्ठताम् आत्मनस्त्यागिनां चैव निवर्तेतोदकक्रिया पाषण्डमाश्रितानां च चरन्तीनां च कामतः गर्भभर्तृद्रुहां चैव सुरापीनां च योषिताम् 86th to 90th shloka of 5th adhyaya Manusmriti. आचार्यं स्वमुपाध्यायं पितरं मातरं गुरुं निहृत्य तु व्रती प्रेतान् नव्रतेन वियुज्यते दक्षिणेन मृतं शूद्रं पुरद्वारेण निर्हरेत् पश्चिमोत्तरपूर्वैस्तु यथा योगं द्विजन्मनः न राज्ञामघदोषोऽस्ति व्रतीनान्न च सत्रिणाम् ऐन्द्रं स्थानमुपासीना ब्रह्मभूता हि ते सदा राज्ञो महात्मिके स्थाने सद्यः शौचं विधीयते प्रजानां परिरक्षार्थम् आसनं चान्न कारणम् डिम्भाहवहतानां च विद्युता पार्थिवेन च गोब्राह्मणस्य चैवार्थे यस्य चेच्छति पार्थिवः 91st to 95th shloka of 5th adhyaya Manusmriti. सोमाग्न्यर्कानीलेन्द्राणां वित्तापत्योर्यमस्य च अष्टानां लोकपालानां वपुर्धारयते नृपः लोकेशाधिष्ठितो राजा नास्या शौचं विधीयते शौचं हि मर्त्यानां लोकेशप्रभवाप्ययम् उद्यतैराहवे शस्त्रैः क्षत्रधर्महतस्य च सद्यः सन्तिष्ठते यज्ञः तथा शौचमिति स्थितिः विप्रशुद्ध्यत्यपस्पृष्ट्वा क्षत्रियो वाहनायुधम् वैश्यः प्रतोदं रश्मीन् वा यष्टिं शूद्रः कृतक्रियः एतद्वोभिहितं शौचं सपिण्डेषु द्विजोत्तमाः असपिण्डेषु सर्वेषु प्रेतशुद्धिन्निबोधत 96th to 100th shloka of 5th adhyaya Manusmriti. असपिण्डं द्विजं प्रेतं विप्रो निर्हृत्य बन्धुवत् विशुध्यति त्रिरात्रेण मातुराप्तांश्च बान्धवान् यद्यन्नमत्ति तेषां तु दशाहेनैव शुध्यति अनदन्नन्नमह्नैव न चेत्तस्मिन् गृहे वसेत् अनुगम्येच्छया प्रेतं ज्ञातिमज्ञातिमेव च स्नात्वा सचैलस्पृष्ट्वाग्निं घृतं प्राश्य विशुध्यति न विप्रं स्वेषु तिष्ठत्सु मृतं शूद्रेण नाययेत् अस्वर्ग्या ह्याहुतिः सा स्यात् शूद्रसंस्पर्शदूषिता ज्ञानं तपोऽग्निराहारो मृन्मनो वार्युपाञ्जनम्
वायुः कर्मार्ककालौ च शुद्धेः कर्तॄणि देहिनाम्. 101st to 105th श्लोका of 5th अध्याय मनुस्मृति. सर्वेषामेव शौचानाम् अर्थशौचं परं स्मृतं योऽर्थे शुचिर्हि सः शुचिर्न मृद्वारि शुचिः शुचिः. क्षान्त्या शुध्यन्ति विद्वांसो दानेन कार्यकारिणः प्रच्छन्न पापाजप्येन तपसा देववित्तमाः. मृत्तो यैः शुध्यते शोध्यं नदीवेगेन शुध्यति रजसा स्त्रीमनो दुष्टा सन्न्यासेन द्विजोत्तमः. अद्भिर्गात्राणि शुध्यन्ति मनः सत्येन शुध्यति विद्या तपोभ्यां भूतात्मा बुद्धिज्ञानेन शुध्यति. एष शौचस्य वः प्रोक्तः शारीरस्य विनिर्णयः नानाविधानां द्रव्याणां शुद्धे शृणुत निर्णयम्. 106th to 110th श्लोका of 5th अध्याय मनुस्मृति. तैजसानां मणीनां च सर्वस्याश्ममयस्य च भस्मनाद्भिर्मृदा चैव शुद्धिरुक्ता मनीषिभिः. निर्लेपं काञ्चनं भाण्डम् अद्भिरेव विशुध्यति अब्जमश्ममयं चैव राजतं चानुपस्कृतम्. अपामग्नेश्च संयोगात् धैमं रौप्यं च निर्बभौ तस्मात्तयोस्वयोन्यैव निर्णेको गुणवत्तरः. ताम्रायः कांस्यरैत्यानां त्रपुणः सीसकस्य च शौचं यथार्हं कर्तव्यं क्षाराम्लोदकवारिभिः. द्रवाणां चैव सर्वेषां शुद्धिरुत्पवनं स्मृतं प्रोक्षणं संहतानां च दारवाणां च तक्षणम्. 111th to 115th श्लोका of 5th अध्याय मनुस्मृति. मार्जनं यज्ञपात्राणां पाणिना यज्ञकर्मणि चमसानां गृहाणां च शुद्धिः प्रक्षालनेन तु चरूणां सृक्स्रुवाणां च शुद्धिरुष्णेन वारिणा स्फ्यशूर्पशकटानां च मुसलोलूखलस्य च. अद्भिस्तु प्रोक्षणं शौचं बहूनां धान्यवाससां प्रक्षालनेन त्वल्पानाम् अद्भिः शौचं विधीयते. त्रयः कृतशौचानां तु वायसी शुद्धिरिष्यते पर्युक्षणाद्धूपनाद्वा मलिनामतिधावनात्. चेलवच्चर्मणां शुद्धिः वैदलानां तथैव च शाकमूलफलानां च धान्यवच्छुद्धिरिष्यते. कौशेयाविकयोरुषैः कुतपानामरिष्टकैः श्रीफलैरंशुपट्टैश्च
क्षौमाणां गौरसर्षपैः. 116th to 120th shloka of 5th adhyaya Manusmriti. क्षौमवच्छङ्कशृङ्गाणाम् अस्थिदन्तमयस्य च शुद्धिर्विजानता कार्या गोमूत्रेणोदकेन वा प्रोक्षणात्तृणकाष्ठञ्च पलालञ्चैव शुध्यति मार्जनोपाञ्जनैर्वेश्म पुनः पाकेन मृण्मयम् मद्यैर्मूत्रैः पूरिषैर्वा स्थीवनैः पूयशोणितैः संस्पृष्टं नैव शुध्येत पुनः पाकेन मृण्मयम् सम्मार्जनोपाञ्जनेन सेकेनोल्लेखनेन च गवाञ्च परिवासेन भूमिः शुध्यति पञ्चभिः पक्षिजग्धं गवाघ्रातम् अवधूतमवक्षुतं दूषितं केशकीटैश्च मृत्प्रक्षेपेण शुध्यति. 121st to 125th shloka of 5th adhyaya Manusmriti. यावन्नापैत्यमेध्याक्ताद् गन्धोलेपश्च तत्कृतः तावन्मृद्वारिचादेयं सर्वासु द्रव्यशुद्धिषु त्रीणि देवाः पवित्राणि ब्राह्मणानामकल्पयन् अदृष्टमद्भिर्निर्णिक्तं यच्च वाचा प्रशस्यते आपशुद्धा भूमिगता वैतृष्ण्ययासु गोर्भवेत् अव्याप्ताश्चेदमेध्येन गन्धवर्णरसान्विताः नित्यं शुद्धः कारुहस्तः पण्येयच्च प्रसारितं ब्रह्मचारिगतं भैक्ष्यं नित्यं मेध्यमिति स्थितिः नित्यमास्यं शुचिस्त्रीणां शकुनिः फलपातने प्रस्रवे च शुचिर्वत्सः श्वामृगग्रहणे शुचिः. 226th to 230th shloka of 5th adhyaya Manusmriti. श्वभिर्हतस्य यन्मांसं शुचितन्मनुरब्रवीत् क्रव्याद्भिश्च हतस्यान्यैः चण्डालाद्यैश्च दस्युभिः शुचिरग्निः शुचिर्वायुः प्रवृत्तो हि बहिश्चरः जलं शुचिविविक्तस्थं पन्था सञ्चरणे शुचिः ऊर्ध्वं नाभेर्यानि खानि तानि मेध्यानि सर्वशः यान्यधस्तान्यमेध्यानि देहाच्चैव मलाश्च्युताः मक्षिका विप्रुषश्छाया गौरश्वः सूर्यरश्मयः रजो भूर्वायुरग्निश्च स्पर्शे मेध्यानि निर्दिशेत् विण्मूत्रोत्सर्गशुद्ध्यर्थं मृद्वार्यादेयमर्थवत् दैहिकानां मलानाञ्च शुद्धिषु द्वादशस्वपि वसा शुक्रमसृङ्मज्जा मूत्रविट्घ्राणकर्णविट् श्लेष्माश्रुदूषिका स्वेदो द्वादशैते नृणां मलाः. 131st to 135th shloka of 5th adhyaya Manusmriti.
एकालिङ्गे गुदे तिस्रः तथैकत्र करे दश उभयोः सप्तदातव्या मृदशुद्धिमभीप्सता एतच्छौचं गृहस्थानां द्विगुणं ब्रह्मचारिणां त्रिगुणं स्याद्वनस्थानां यतीनां तु चतुर्गुणम् कृत्वा मूत्रं पुरीशं वा खान्याचान्त उपस्पृशेत् वेदमध्येष्यमाणश्च अन्नमश्नश्च सर्वदा त्रिराचामेदपः पूर्वं द्विः प्रमृज्यात्ततो मुखं शारीरं शौचमिच्छन् हि स्त्रीशूद्रस्तु सकृत्सकृत् शूद्राणां मासिकं कार्यं वपनं न्यायवर्तिनां वैश्यवच्छौचकल्पश्च द्विजोच्छिष्टं च भोजनम् 136th to 140th shloka of 5th adhyaya Manusmriti. नोच्छिष्टं कुर्वते मुख्या विप्रुषोऽङ्गे पतन्ति याः न श्मश्रूणि गतान्यास्यं न दन्तान्तरधिष्ठितम् अजाश्वं मुखतो मेध्यं गावो मेध्याश्च पृष्ठतः ब्राह्मणाः पादतो मेध्याः स्त्रियो मेध्याश्च सर्वतः गौरमेध्यामुखे प्रोक्ता अजामेध्या ततः स्मृता गोः पुरीशं च मूत्रं च मेध्यमित्यब्रवीन्मनुः स्पृशन्ति बिन्दवः पादौ य आचमयतः परान् भौमिकैस्ते समाज्ञेया न तैराप्रयतो भवेत् दन्तवद्दन्तलग्नेषु जिह्वास्पर्शेषु चेन्न तु परिच्युतेषु तत्स्थानात् निगिरन्नेव तच्छुचि उच्छिष्टेन तु संस्पृष्टो द्रव्यहस्तः कथञ्चन अनिधायैव तद्द्रव्यम् आचान्तः शुचितामियात् वान्तो विरिक्तः स्नात्वा तु घृतप्राशनमाचरेत् आचामेदेव भुक्त्वान्नं स्नानं मैथुनिनः स्मृतम् अनृतो तु मृदा शौचं कार्यं मूत्रपुरीशवत् ऋतौ तु गर्भं शङ्कित्वा स्नानं मैथुनिनः स्मृतम् सुप्त्वा क्षुत्वा च भुक्त्वा च निष्ठीव्योक्त्वा नृतानि च पीत्वापोध्येष्यमाणश्च आचामेत् प्रयतोऽपि सन् 141st to 145th shloka of 5th adhyaya Manusmriti. एष शौचविधिः कृत्स्नो द्रव्यशुद्धिस्तथैव च उक्तो वः सर्ववर्णानां स्त्रीणां धर्मान् निबोधत बालया वा युवत्या वा वृद्धया वापि योषिता न स्वातन्त्र्येण कर्तव्यं किञ्चित् कार्यं गृहेष्वपि बाल्ये पितुर्वशे तिष्ठेत् पाणिग्राहस्य यौवने पुत्राणां भर्तरि प्रेते न भजे स्त्रीस्वतन्त्रताम् पित्रा भर्त्रा सुतैर्वापि नेच्छेद्विरहमात्मनः येषां हि विरहेण स्त्री गर्ह्ये कुर्यादुभे कुले
सदा प्रहृष्टया भाव्यं गृहकार्येषु दक्षया सुसंस्कृतोपस्करया व्यये चामुक्तहस्तया. 146th to 150th shloka of 5th adhyaya Manusmriti. यस्मै दद्यात् पिता त्वेनां भ्राता वानुमते पितुः तं शुश्रूषेत जीवन्तं संस्थितं च न लङ्घयेत् मङ्गलार्थं स्वस्त्ययनं यज्ञश्चासां प्रजापतेः प्रयुज्यते विवाहेषु प्रदानं स्वाम्यकारणम् अनृतावृतुकाले च मन्त्रसंस्कारकृत्पतिः सुखस्य नित्यं दातेः परलोके च योषितः विशीलः कामवृत्तो वा गुणैर्वा परिवर्जितः उपचर्यस्त्रिया साध्व्या सततं देववत्पतिः दानप्रभृतिया तु स्यात् यावदायुः पतिव्रता भर्तृलोकं न त्यजति यथैवारुन्धति तथा नास्ति स्त्रीणां पृथग्यज्ञो न व्रतं नाप्युपोषणम् पतिं शुश्रूषते येन तेन स्वर्गे महीयते पत्यौ जीवति या तु स्त्री उपवासं व्रतं चरेत् आयुष्यं हरते भर्तुः नरकं चैव गच्छति. 151st to 155th shloka of 5th adhyaya Manusmriti. पाणिग्राहस्य साध्वी स्त्री जीवतो वा मृतस्य वा पतिलोकमभीप्सन्ति नाचरेत् किञ्चिदप्रियम् कामन्तु क्षपयेद्देहं पुष्पमूलफलैः शुभैः न तु नामापि गृह्णीयात् पत्यो प्रेते परस्य तु आसीता मरणात् क्षान्ता नियता ब्रह्मचारिणी यो धर्म एकपत्नीनां काङ्क्षन्ति तमनुत्तमम् अनेकानि सहस्राणि कुमारब्रह्मचारिणां दिवङ्गतानि विप्राणाम् अकृत्वा कुलसन्ततिम् मृते भर्तरि साध्वी स्त्री ब्रह्मचर्ये व्यवस्थिता स्वर्गं गच्छत्यपुत्रापि यथा ते ब्रह्मचारिणः. 156th to 160th shloka of 5th adhyaya Manusmriti. अपत्यलोभाद्या तु स्त्री भर्तारमतिवर्तते सेहनिन्दामवाप्नोति पतिलोकाच्च हीयते नान्योत्पन्ना प्रजास्तीह न चाप्यन्यपरिग्रहे न द्वितीयश्च साध्वीनां क्वचिद्भर्तोपदिश्यते पतिं हित्वापकृष्टं स्वम् उत्कृष्टं या निषेवते निन्द्यैव सा भवेल्लोके परपूर्वेति चोच्यते व्यभिचारात्तु भर्तुस्त्री लोके प्राप्नोति निन्द्यताम् शृगालयोनिं प्राप्नोति पापरोगैश्च पीड्यते पतिं या नाभिचरति मनोवाग्देहसंयुता सा भर्तृलोकमाप्नोति सद्भिः साध्वीति चोच्यते
161st to 165th shloka of 5th adhyaya Manusmriti. अनेन नारीवृत्तेन मनोवाग्देहसंयुता इह ग्रियां कीर्तिमाप्नोति पतिलोकं परत्र च। एवं वृत्तां सवर्णां स्त्रीं द्विजातिः पूर्वमारिणीं दाहयेदग्निहोत्रेण यज्ञपात्रैश्च धर्मवित् भार्यायै पूर्वमारिण्यै दत्त्वाग्नीनन्त्यकर्मणि पुनर्दारक्रियां कुर्यात् पुनराधानमेव च। अनेन विधिना नित्यं पञ्चयज्ञान्नहापयेत् द्वितीयमायुषो भागं कृतदारो गृहे वसेत्। इति मानवे धर्मशास्त्रे भृगुप्रोक्तायां संहितायां पञ्चमोऽध्यायः 166 to 169th shloka of 5th adhyaya Manusmriti. Here ends 5th chapter.